श्रीरस्तु शुभमस्तु अविघ्नमस्तु कल्याणमस्तु श्रीवेङ्कटेश्वरध्यानमु श्रीवेङ्कटेशमतिसुन्दरमोहनाङ्गं श्रीभूमिकान्तमरविन्ददलायताक्षं प्राणप्रियं प्रविमलसत्करुणाम्बुरासिं ब्रह्मेशवन्द्यमनिशं वरदं भजामि अखिलविबुधवन्द्यं विश्वरूपं सुरेशं अभयवरदहस्तं कञ्जजाक्षं रमेशं जलधरनभकान्तिं श्रीमहिभ्यां समेतं परमपुरुषमाद्यं वेङ्कटेशं नमामि। वेङ्कटेशो वासुदेवो वारिजासनवन्दितः स्वामी पुष्करिणीवासः शङ्खचक्रगदाधरः पीताम्बरधरदेवो गरुडारूढशोभितः विश्वात्मा विश्वलोके विजयो वेङ्कटेश्वरः यो देवो विवर्तते कलियुगे वैकुण्ठलोकस्थितो भक्तानां परिपालनाय सततं कारुण्यवारान्निधिः श्रीशेषाख्यमहेन्द्रमस्तकमणिर्भक्तैकचिन्तामणिः श्रीमद्वेङ्कटभूधरेन्द्ररमणः कुर्याद्दरिं मङ्गलम् इति श्रीवेङ्कटेश्वरध्यानं समाप्तम्।